आरम्भं कुर्मः। अत्र वस्तुतया अस्माकं डालस् गणस्य कृते प्रथमतया वयं धन्यवादं वदामः। किमर्थमित्युक्ते एतादृश एकस्य वर्गस्य आयोजनं ते कृतवन्तः। संस्कृतभारत्याः 25तमवर्षाचरणस्य भागरूपेण वयं भिन्नभिन्नकार्यक्रमान् कुर्मः। तत्रैव एकैकप्रदेशे एकैकरीत्या कार्यक्रमाणाम् आयोजनं वयं कुर्मः। अत्र अधुना नन्दिकेश्वरकाशिका इति ग्रन्थस्य व्याकरणस्य वेदान्तस्य च व्याकरणशास्त्रस्य वेदान्तशास्त्रस्य च समन्वयः कथं भवति इति भगवता माहेश्वरेण तदनन्तरं नन्दिकेशेन तदनन्तरम् उपमन्युना च निरूपितमस्ति। तदेव वयम् अत्र पठन्तः स्मः। 5 दिनानि बहु अपर्याप्तानि पठनार्थम्। इदानीं भवन्तः ज्ञातवन्तः स्युः, प्रथमसूत्रस्य व्याख्यानार्थं प्रथमसूत्रद्वयस्य व्याख्यानार्थं वस्तुतया दिनद्वयं वयं स्वीकृतवन्तः। तदनन्तरं ह्यः 8-9 सूत्राणि वयं दृष्टवन्तः। 14 सूत्रेषु अवशिष्टानि सूत्राणि वयम् अद्य समापयामः। तस्मात् क्षम्यताम् इति प्रथममेव वदामि। किञ्चित् वेगेन गच्छामि, नो चेत् पूर्णता न भवति। तस्मादेव यदा कदापि वयं सर्वे इदानीं पुस्तकमपि अस्माकं हस्ते अस्ति। माहेश्वरसूत्राणि केवलं न, तस्य नन्दिकेशकृत काशिकामपि वयं प्राप्तवन्तः। उपमन्युना कृत व्याख्यानमपि वयं प्राप्तवन्तः। वयं स्वयं किञ्चित् अध्ययनं कुर्मः, पठामः। तस्य अन्तरङ्गं प्रति एकैकसूत्रं स्वीकृत्य केवलं कादम्बरी पठनमिव, कादम्बरी इत्युक्ते नोवेल् पठनमिव उपरि पठनेन वयं किमपि अवगन्तुं न शक्नुमः। तत्र उपनिषत् भाषा अपि अस्ति, शास्त्रभाषा अपि अस्ति। तस्मात् अनुभवतले एकमेकं कार्यम् आनेतुं वयं प्रयत्नं कुर्मः। यदा यदा सूत्रं पठामः, अयुण् इति सूत्रं पठामः, तत्र किं किम् अस्ति किल, मन्दं मन्दम् अहम् उक्तवान्, द्विविधं वयं तस्य सूत्रस्य अन्तः वयं प्रवेष्टुं शक्नुमः। एकमस्ति आधुनिक शस्त्रक्रियारीत्या अपि गन्तुं शक्नुमः, अथवा मनसा तत् स्वीकृत्य जप ध्यान प्राणायाम तादृशरीत्या चिन्तनरीत्या तत्र
एकरीत्या वयं प्रवासं कर्तुं शक्नुमः। यदा प्रपञ्चे अन्य जीविनः सन्ति, सर्वेषाम् उपयोगाय भवेत् इति बुद्ध्या, सर्वेषाम् आनन्दः भवतु इति चिन्तनेन एकस्य शास्त्रस्य अध्ययनं कुर्मः, तस्य अध्यापनं च कुर्मः चेत् ततः कीदृशं फलं मिलति इत्युक्ते अद्भुतकरं भवति। अधुनातनकाले शीघ्रम् अवगन्तुम् एकम् उदाहरणं वदामि। आयुर्वेदचिकित्सा, अलोपति चिकित्सा द्वयोः कः भेदः अस्ति इति भवन्तः स्वयं चिन्तयन्तु। आयुर्वेदचिकित्सायाम् अपि धनार्जनं, बिस्नेस् मैण्ड् इति वयम् आनेतुं शक्नुमः, किन्तु तस्य शास्त्रस्य उपज्ञातारः ये आसन् ते सर्वे आयुः वेदः, वेदः इत्युक्ते नालेज्, ज्ञानम्, आयुः वेदः इत्युक्ते कः अर्थः वयं जानीमः, लैफ् नालेज् इति सामान्यतया आङ्ग्लेयभाषायां वदामः। आयुर्वेदः इति पदे एव संस्कृतिः अपि अस्ति, जीवनमपि अस्ति, कथं तस्य उपयोगः करणीयः इत्यपि तत्र सूचितमस्ति। अनन्तरं शास्त्रस्य अन्तः यदा वयं प्रविशामः तदानीं वयं द्रष्टुं शक्नुमः समग्रप्रपञ्चस्य अपि एक तुलनात्मकचिन्तनम्। इत्युक्ते गीतायां वयं दृष्टवन्तः, समग्रगीतायां वयं पश्यामः किमस्ति, पारस्पर्यजीवनं। तदर्थं किं करणीयं मनुष्येण? त्यागः करणीयः, समर्पणं करणीयं खलु। समर्पणे त्यागे एव आनन्दः भवति, कस्मिन्नपि विषये भवतु। वयम् ईश्वरेण ज्ञानाग्निना अनुगृहीताः चेत् ज्ञानस्य दानं करोतु, धनेन श्रिया अनुगृहीताः सन्ति चेत् तस्य दानं करोतु। प्रतिभाः, भिन्नभिन्नप्रतिभाः, सङ्गीतं, नृत्यं किल, चित्रकला, अनेकप्रतिभाः सन्ति। भगवान् सर्वेषां कृते किमपि दत्तवान् अस्ति, तद् विना सृष्टिः न भवति। एकेन उद्देश्येन एव एका सृष्टिः भवति। तस्य अवगमनमस्ति प्रथमकार्यं। मम जीवनस्य उद्देशः कः, मम लक्ष्यं, जीवनलक्ष्यं किम्? अस्माकम् अध्ययनस्य अथवा गवेषणस्य, चिन्तनस्य अधिकसमयः, अधिकभागः अस्माभिः तत्र व्ययः करणीयः। कापि विद्या लोके न्यूना अथवा उन्नता इति नास्ति। तदर्थमेव वयं
अस्मिन् सन्दर्भे अक्षराणां पाठनम् इति माहेश्वरसूत्राणि वयं स्वीकृतवन्तः। जनाः चिन्तयन्ति किल, अक्षराणि पठन्तु इत्युक्ते किम्, अहं न जानामि वा? अस्माकं वर्गेषु एव वयं पश्यामः किल, एकवारं L1 आगच्छति चेत् पुनः अग्रिमवर्षे भवान् अत्रैव पठतु इति वदामः चेत् केऽपि न इच्छन्ति। प्रतिवर्षं L1, L2, L3, L4, L5 कति गच्छति इति न जानामि। एवम् अग्रे अग्रे कर्तुमेव सर्वे इच्छन्ति। वस्तुतया एवं नास्ति। पुनः पुनः वयं सामान्यकार्याणि एव कुर्मः चेत् तत्र भगवता उच्यते अक्षराभ्यासः इति वदति। अक्षराणाम् अभ्यासः, अभ्यासः इत्युक्ते किम् इति स्वयं चिन्तयामः खलु। पुनः पुनः करणम्। अहं योगासनं पठितवान्, किन्तु प्रतिदिनम् अहं तत्र अभ्यासं न करोमि चेत् कः लाभः अस्ति तेन? एवमेव साक्षात् परमेश्वरेण तस्य अत्यन्तसमीपे विद्यमाननन्दिकेशाय कथम् अक्षराणां द्वारा समग्र अद्वैतसिद्धान्तस्य बोधनं कृतवान् इति अस्माभिः एतस्मात् ग्रन्थात् अवगन्तव्यम्। तदा एव एतस्य पठनस्य आनन्दः भवति। इतोपि अवशिष्टेषु सूत्रेषु यदा वयम् अग्रे चलामः तदानीं वयम् अवगन्तुं शक्नुमः एतस्य सूत्रस्य विषये अहम् एकवारमपि एतादृशरीत्या न चिन्तितवान्। कदा अहं पठितवान् एतानि सूत्राणि, किन्तु किमर्थं मम मनसि एवं न अभवत्? उपमन्योः मनसि अथवा नन्दिकेशस्य मनसि भगवान् समानसूत्राणि एव उक्तवान् खलु। तेषां मनसि किमर्थम् एतादृशं चिन्तनम् अभवत्? तत्र एव पात्रता इति एकं वदति। शुद्धं स्वच्छं स्फटिकम् उत्तमं पात्रं भवेत् किल। दुग्धमेव परिवेशयति चेदपि पात्रं शुद्धं नास्ति चेत् निमेषाभ्यन्तरे दुग्धं विषमयं भवति। तस्मात् वयं शास्त्रमेव पठामः, ज्ञानं प्राप्नुमः, सर्वं सत्यमस्ति, किन्तु तेन द्वारा विनयादि गुणैः अस्माकम् अन्तःकरणशुद्धिः भवेत्। अन्तःकरणशुद्धिनिमित्तम् अस्माभिः किं किं करणीयं? मनः स्वच्छं भवेत्। कथं मनः स्वच्छं भवति? तानि कार्याणि एव इतः परं हयवरट् इति सूत्रतः आरभ्य तादृशानि कार्याणि एव भगवान् बोधयति। सूत्राणाम् अन्तः प्रविश्य तत्र अस्माकं चिन्तनस्य व्यापारं यदा वयं कुर्मः तत्र एकक्षीरसागरमथनं करणीयम्। तदानीं ततः नवनीतरूपेण उत्तम शुभ्र चिन्तनानि बहिः आगच्छति। कदाचित् लक्ष्मीः आगच्छति, कदाचित् चन्द्रः आगच्छति,
अन्ततो गत्वा मोक्षं साक्षात् अमृतस्यैव प्राप्तिः ततः भवति। किन्तु तावत् पर्यन्तं यदा यदा एकमेकं मिलति तदा तस्य कीदृशः उपयोगः करणीयः। लक्ष्मी प्राप्ता ततः लक्ष्मीं कुत्र समर्पितवन्तः? विष्णोः समीपं। विष्णुः इत्युक्ते सा शक्ति का अस्ति? वयं पठितवन्तः, प्रथमसूत्रे एव पठितवन्तः। उ इत्युक्ते किं? व्याप्तिः। व्याप्नोति इति कारणेन विष्णुः। यत्किमपि उत्तमम् ऐश्वर्यं मम भवति चेत् मम गृहे एव, मम कपाटिकायाम् एव मम बृहत् बृहत् तालान् स्थापयित्वा कुञ्चिकया तत्र कीलयित्वा अन्य केनापि द्रष्टुं न शक्यते इति गत्वा स्थापनं वा, अथवा बैंक मध्ये स्थापयित्वा तत्र लॉकर मध्ये स्थापयित्वा अन्ततो गत्वा स्विस् बैंक पर्यन्तं गत्वा समुद्रस्य अधः अस्ति इति वदन्ति तत्र बैंक केनापि उपयोगं कर्तुं न शक्यते इति स्थानेषु स्थापयित्वा मरणं प्राप्नोति चेत् कः लाभः? भवतः अहङ्कारस्य वर्धनं भवति। तद् विहाय मम यावद् आवश्यकं तावत् यदा प्राप्नोति तदा एतादृशकार्याणि स्थगनीयानि। भोजनं कर्तुं मम हस्ते अस्ति, एकं कुटीरं वासनिमित्तम् एकं कुटीरम् अस्ति, अन्यत् किम् आवश्यकम्? वस्त्राणि धर्तुम् अहम् अद्य क्रेतुं शक्नोमि, मम हस्ते अस्ति, नो चेदपि तत्सर्वं मिलति। एवं न चिन्तयतु। यत्किमपि न आवश्यकम् इति भवान् चिन्तयति चेत् अस्माकं पुरतः तानि वस्तूनि यथेष्टम् आगच्छन्ति। विद्या तादृशरूपेण न आगच्छति। तत्र आग्रहेण अभ्यासः करणीयः। तस्मादेव अक्षराभ्यासः इति वदति। एतादृशानि बहूनि चिन्तनानि अस्माकम् अन्तरङ्गे स्वयमेव भवति। तदर्थमेव एतादृशग्रन्थानां पठनम् अस्माभिः करणीयम्। वयं समयाभावकारणेन सूत्रं प्रति शीघ्रं प्रविशामः, किन्तु केवलं सूत्राणि पठन्ति चेत् न पर्याप्तं किल? तस्य उपयोगः कथम् इत्यपि अस्माभिः ज्ञातव्यम् इति कारणेन एतावत् पर्यन्तम् उक्तवान्। वयं प्रार्थनां कृतवन्तः। इदानीम् एतानि सूत्राणि सर्वमपि वयं पठितवन्तः। गतदिनेषु आहत्य वयम् अच् इति समापितवन्तः। अयुण् ऋलक् एयोङ् ऐऔच् पर्यन्तं वयं पठितवन्तः। वयं ह्यः उक्तवन्तः अद्य वयम् अन्य सूत्रं प्रति गच्छामः, हायवरेट्। अस्मिन् विषये अपि मया किञ्चित् इव उक्तमासीत्। अत्र किं भवति? आकाशः, जलं, वायुः, अग्निः, चत्वारि कार्याणि एव। ह य व र। कथम् एवं वयं निश्चयं कुर्मः? किञ्चित् अन्य शास्त्राणामपि अध्ययनम् अस्माभिः करणीयम्। सर्वाणि शास्त्राणि, भारतीयशास्त्राणि परस्परसम्बन्धिताः, एकस्य विरुद्धं नास्ति। एतद् अस्माभिः प्रथमं पठनीयम्। आधुनिककाले केचन लिखन्ति वैशेषिकस्य विरुद्धमस्ति न्यायः, न्यायस्य विरुद्धमस्ति वेदान्तः। एवं न। यत्र वैशेषिकं समापयति, यत्र विशेषः इति ज्ञानस्य समापनं करोति कणादमहर्षिः, ततः एव न्यायशास्त्रस्य आरम्भः।
यत्र न्यायशास्त्रस्य समापनं भवति तत्र एव वेदान्तस्य आरम्भः। सर्वाणि शास्त्राणि परस्परं सम्बन्धिताः, कुत्रापि परस्पर स्पर्धा न आसीत् पूर्वतनकाले। सर्वत्र ज्ञानस्य अङ्गीकारः आसीत्। वयं जानीमः चार्वाकमपि अङ्गीकृतवन्तः अस्माकं ज्येष्ठाः खलु। चार्वाकमपि किं वदति स्म? ऋषि इत्येव वदति, चार्वाक ऋषिः। सः कीदृशः आसीत् वयं जानीमः। चारुवाक्, तस्य वाक् यदस्ति सुन्दरं भवति स्म, तस्मादेव चार्वाकः इति नाम। तादृशकाले इत्युक्ते किं, कियत् सुन्दरमस्ति। भस्मीभूतस्य देहस्य पुनरागमनं कुतः, ऋणं कृत्वा घृतं पिबेत् इति वदति सः। कियद्वा क्रेडिट् कार्ड् उपयोगं करोतु, ऋणं कृत्वा किल, वयं तदेव कुर्मः खलु। घृतं पिबेत्, प्रतिदिनम् अमूल्यानि वस्त्राणि, अनन्तरं तादृश्यः पादरक्षाः। कति रूप्यकाणि जनाः पादरक्षानिमित्तम् उपयोगं कुर्वन्ति, विशिष्य अमेरिका राज्ये। कति पादरक्षाः सन्ति अस्माकं, कति पादरक्षाणाम् आवश्यकता अस्ति वस्तुतया। अनन्तरं नखस्य सौन्दर्यं वर्धयितुं, भ्रू सौन्दर्यं वर्धयितुं, श्मश्रु सौन्दर्यं वर्धयितुं, नेत्रस्य सौन्दर्यं वर्धयितुं कुत्र कुत्र धनस्य व्ययं कुर्मः। नखलोमादिकार्याणि उपेक्षणीयानि इति उक्तवन्तः। यदा यदा काले काले नखकर्तनं, केशकर्तनम् अथवा केशसंरक्षणं कथं करणीयमिति अस्माकं जनाः पाठितवन्तः। कति रूप्यकाणां व्ययं वयं कुर्मः किल। प्रातःकालतः आरभ्य एकमनुष्यः चिन्तयतु, एकवर्षम् अहं मम केशालङ्कारनिमित्तं, मम नखानाम् अलङ्काराय, मम पादस्य अलङ्काराय, संरक्षणाय न, संरक्षणमिति वदामः वयं, नखे किमपि पेण्ट् स्थापयति चेत् नखस्य संरक्षणं भवति वा, ओरिजिनल् यदस्ति तस्य नष्टं भवति वा। एवं सर्वविध यद्यत् न करणीयम् इति उक्तवन्तः तत् सर्वमपि वयं कुर्मः। किमर्थम् उक्तवान्? आन्तरङ्गिकं प्रति गमने किञ्चिदपि अस्माकम् इच्छा नास्ति। मम नखस्य विषये अहं बहु चिन्तयामि किल। न्यूनातिन्यूनं मासे किं सप्ताहे एकवारं ब्यूटी पार्लर् गत्वा वयम् एतत् सर्वं कुर्मः। अहम् एकस्य विषये अथवा एकस्याः विषये न वदन्नस्मि। आहत्य अमेरिकां भवन्तः पश्यन्तु, वयं कुत्र जीवनं कुर्मः, तत्रत्य 80% जनानां जीवनविषये वदन्नस्मि, अन्यथा व्याख्यानं न करोतु। तस्मात् किन्तु मम प्राणविषये का चिन्तयति, अनन्तरं किल आत्मविषये, तत्सर्वं तत्र भवतु। मम चैतन्यविषये अहं केन कारणेन जीवामि इति कति जनाः चिन्तयन्ति। तदेव रमणमहर्षि उक्तवान्, तादृशचिन्तनम् अन्तरङ्गे आगच्छति चेत् स्वस्य मनसः विषये, स्वस्य स्वभावस्य विषये, स्वस्मिन् त्रिगुणं कथं कार्यं करोति, सत्त्व रजस् तमो गुणानि कथं सन्ति, एतादृशविषयेषु अस्माकं सर्वविधपठनं तत्र गच्छेत्। भगवद्गीतां पठतु, नन्दिकेश्वरकाशिकां पठतु, स्तोत्राणि पठतु, महिषासुरमर्दिनी स्तोत्रं पठतु, यत्किमपि पठतु, योगशास्त्रं पठतु, भवान् व्याकरणशास्त्रं पठतु, सर्वाणि कार्याणि स्वस्य परिष्काराय भवेत्, स्वस्य आन्तरङ्गिकचिन्तनाय भवेत्। स्वयं अन्तः अस्माभिः प्रयाणं करणीयं। रामायणं पठित्वा अयनं कुत्र करणीयं? रामस्य अयनमस्ति रामायणं खलु।
रामस्य समीपम् अस्माभिः गन्तव्यं चेत् स्वस्य अन्तरङ्गं प्रति यात्रा करणीया नो चेत् रावणसमीपं गच्छति श्रीलङ्कायाम् अन्तरङ्गं प्रति यदा गच्छति तदा एव वयं रामम् आत्मा रामः इति वयं वदामः किल सङ्गीते कति तादृशगीतानि सन्ति किल त्यागराज भगवत् साक्षात् ईश्वरतुल्यः सः कथं रामं कथं दृष्टवान् तादृशरीत्या अस्माभिः कमपि शास्त्रं पठन्तु तादृशरीत्या चिन्तनीयम् अलोपति पठतु आयुर्वेदं पठतु अथवा मेडिसिन् इति पठतु अथवा गणितं पठतु सर्वमपि आर्यभट्टः किल गणितशास्त्रद्वारा कथं मोक्षपर्यन्तं गतवान् अस्माभिः द्रष्टव्यम् ग्रहाणां चलनेन जीवने कथं परिवर्तनम् आगच्छति कथं कष्टं भवति कथं सुखं भवति तस्य परिहाराय किं करणीयं कथं तपः तेषां तादृशमेव अत्रापि इदानीं पश्यतु उदाहरणार्थम् अहम् उक्तवान् अत्र किञ्चित् अन्तः प्रविश्य पश्यतु अत्र वदति नन्दिकेशने उक्तं हकाराद् व्योमसंज्ञं च यकाराद् वायुरिच्यते रकाराद् वह्निस्तोयं च स्तोयं तु वकारादिति वै स एव वाक् वाक् इत्युक्ते एतदेव इति उक्तवान् किं वाक् हकार आकाशः वकार जलं यकार वायुः रकार अग्निः एतत् सर्वं कुत्र उक्तमस्ति अन्यस्थानेषु एतत् सर्वं वयं द्रष्टुं शक्नुमः इदानीं भूमिविषये अग्रिमसूत्रे वदति तस्य कारणमपि भगवान् बोधयति किन्तु अत्र भूमि अनन्तरं जलमस्ति किल जलं कुत्र भवति भूम्यां जलं भवति अस्माभिः चिन्तनीयं सर्वदा अस्माकं शरीरे अस्माकम् अन्तरङ्गे जलस्य स्थानं कुत्र नाभि यत्र अस्ति तस्य पृष्ठतः तन्त्रशास्त्ररीत्या पश्यामः चेत् तत्र एकं चक्रमस्ति मणिपूरकचक्रम् इति वदति तस्मिन् चक्रे मध्यभागे दलानि सन्ति तत्र दलानां मध्ये 6 पद्मानि सन्ति तत्र एक मध्यभागे विद्यमानचक्रम् अथवा पद्मं तत्र मध्यभागे भवति इति अक्षरमस्ति व इति जलस्य बीजमस्ति तस्मादेव तन्त्रशास्त्रस्य प्रकटरीत्या यदा पूजां करोति तदानीं वयं श्रुतवन्तः स्युः वम् अपात्मना जलं कल्पयामि भगवान् भगवतः पूजां करोति मम हस्ते जलमपि नास्ति गन्धमपि नास्ति पुष्पमपि नास्ति दीपं धूपं किमपि नास्ति इति चिन्तयतु कथं पूजां कुर्वन्ति मानसपूजा इति वदन्ति तत्र अक्षराणि उपयुज्य हस्तयोः उपयोगेन वयं सङ्कल्पशक्त्या एतानि सर्वाणि कार्याणि ईश्वराय समर्पयितुं शक्यते तत्र अस्ति वम् अपात्मन अप् इत्युक्ते जलं वम् अपात्मना जलं कल्पयामि वम् इति अक्षरेण अहं जलं कल्पयामि उदरम् इति स्थानमस्ति उदरम् इत्युक्ते नाभि पृष्ठतः मातुः उदरे वयं सर्वे यत्र जन्म प्राप्तवन्तः अस्माकं प्रथमसृष्टि कुत्र आसीत् जले किल तत्र जलमस्ति जलस्य स्थानमस्ति तत्र कियत् पर्यन्तं तद् चिन्तनं गच्छति इत्युक्ते सामान्यशरीरे पश्यतु शरीरतः मनोलोकं प्रति गच्छतु तत्रापि जलस्य स्थानं तत्रैव ततः बुद्धि प्रति विचारलोकं प्रति गच्छतु तत्रापि तत्र अस्ति पुनः यदा माया
अनन्तरम् आत्मा इति भवति, तत्र कोऽपि भेदः नास्ति, तत्तु शरीरे सर्वत्र भवति, सर्वस्मिन् स्थाने प्रतिकोशे अस्माकं जीवः अस्ति खलु, प्रतिकोशे आत्मा भवति, तत्र जीवः अस्ति चेदपि नास्ति चेदपि भवति, तदपि भिन्नविषयः। तावत्पर्यन्तं गन्तव्यं चेत् निर्गुणम् अनन्तरं सगुणं सर्वम् एकमेव इति ज्ञानम् अस्माभिः प्राप्तव्यं। सामान्यजीवने अहं वदन्नस्मि, वम् अपात्मना जलं कल्पयामि इति स्थाने जलं वकारस्य साधनया अस्माकम् उदरे विद्यमानरोगाणां समाप्तिः वयं कर्तुं शक्नुमः। उदररोगस्य कृते अत्यन्तम् उत्तमम् औषधं किं? जलमेव। भिन्नभिन्नकार्याणि सन्ति तत्र। जलेन जलस्य शक्तिः ज्ञात्वा तत्र कोऽपि गवेषणं करोति चेत्, रिसर्च् करोति चेत् अद्भुतकरं कार्यं वयं स्रष्टुं शक्नुमः। किन्तु किं कुर्मः? वयं सर्वे अपि बहुकालतः आङ्ग्लेयभाषायाः पाश्चात्यानां पृष्ठतः श्वेतकायानां पृष्ठतः धावन्तः स्मः। सर्वविधकार्येषु, वस्त्रधारणे, भोजने, सम्भाषणे, किल वासे, गृहनिर्माणे, अनन्तरं कथम् अस्माकं शरीरस्य मनसः बुद्धेः परिवर्तनं न भवति? यस्मिन् कस्मिन्नपि विषये यदा चिन्तयितुं वयम् उपविशामः, बहु शीघ्रम् आङ्ग्लेयचिन्तनं, वैदेशिकचिन्तनं, पाश्चात्यचिन्तनं, बिस्नेस् चिन्तनं, लाभचिन्तनं, ममैवति चिन्तनं सर्वम् आगच्छति जनानां। ततः किञ्चित् वा मोक्षं प्राप्तुं, किञ्चित् वा मोचनं प्राप्तुं संस्कृतपठनेन करोति चेत् अस्माकं संस्कृतपठनं लाभाय भवति। नो चेत् संस्कृतं पठित्वा संस्कृत इति वयं विक्रयणं कुर्मः चेत् तदपि शक्यते किल। अस्माकं मस्तकेपि न प्रविशति। इदानीं धनार्थम् एतत् कार्यं न करोतु इति वदति चेत् अस्माकं मनसि अपि न भवति। यस्य कस्यापि धैर्यमस्ति वा, त्रीणि कार्याणि विक्रयणं न करणीयम् इति भारते सर्वविधशास्त्रमपि पाठितमस्ति। किं? विद्या, भोजनम्, औषधम्। किमर्थं कलि एतावत् अधिकं वर्धितमस्ति इत्युक्ते एतानि त्रीणि कार्याणि एव अद्य अत्यन्तम् अधिकं विक्रयणं करोति। यः कोऽपि धनिकः एतादृशचिन्तनं यस्य मस्तके गतम्, अथवा वयं सर्वे मिलित्वा एक भोजनालयं यत्र कुत्रापि वयं स्थापयामः, अस्मिन् भोजनालये अन्नपूर्णा इति नाम भवतु, अस्मिन् भोजनालये यः कोऽपि आगच्छतु, आनन्देन सन्तोषेण खादतु, किन्तु तदनन्तरं धनम् अस्माभिः न स्वीकरणीयम्। भारतीयसंस्कारस्य प्रचारं वयं कथं कुर्मः? वेदे तदस्ति, उपनिषत् मध्ये एतदस्ति, जीवने कुत्र अस्ति? कुत्र जीवने वयं प्रदर्शयितुं शक्नुमः? नो चेत् एतादृशकथनस्य मूल्यं किम्? तस्मादेव अस्माकं भारतीयानां नाम अभवत् उपदेशकाः। यत्र कुत्रापि गत्वा उपदेशं करोति, यथेष्टम् उपदेशं करोति, स्वयं किञ्चिदपि न चिन्तयति। अहं चिन्तयामि, जनरेशन् टु जनरेशन् टु जनरेशन् जीवनं कर्तुं धनं सम्पादितवन्तः सन्ति केचन। एकवारं भारतीयसंस्कृतेः एकं कार्यम् इति वयं बोधयितुं शक्नुमः खलु। पूर्वं मन्दिरेषु एवम् आसीत्, नैवेद्यस्य कोऽपि धनं न स्वीकरोति स्म। कति अस्माकं मातापितरः यदा आसन् इत्युक्ते तेषां काले
50 वर्षपूर्वं कुत्रापि ग्रामीणमन्दिरे अन्वेषणं कुर्वन्तु कति दरिद्राः ततः तत्र नैवेद्यभोजनं खादित्वा जीवनम् अग्रे कृतवन्तः अद्य शक्यते वा अद्य अत्यधिकं धनं कस्मिन् मन्दिरे आगच्छति तत्र अत्यधिकं धनं भवति प्रसादस्य एतत् सर्वं वक्तुं सरलं मन्दिरस्य विषये वक्तुम् अस्माकं कष्टं किम् अहं वदामि अस्माकं जीवनं तादृशं भवेत् मम गृहं तादृशं भवेत् किल मम गृहे अहं किमर्थम् अन्यस्य भोजनं दातुं न शक्नोमि चिन्तनीयम् अस्माभिः मासे एकवारं वा अथवा सप्ताहे एकवारं वा एकस्य कृते अहं भोजनं न ददामि चेत् अहं भोजनं न करोमि इति चिन्तनीयम् कतिविधभोज्यानि वयं गृहे निर्माणं कुर्मः भगवतः अनुग्रहः नास्ति इति कारणेन किमपि खादितुं शक्यते वा सर्वाणि कार्याणि पश्यामः यद् अहं किञ्चित् अधिकम् इच्छामि तद् खादामि चेत् उदरपीडा अथवा उदरे सम्पूर्णं ग्यास् अस्ति किल वयमेव वदामः किल उपासना करणीया जीवने अनुवर्तनं करणीयं स्वस्य जीवने पालनीयं तदर्थमेव शास्त्रस्य अध्ययनं करणीयम् शास्त्राध्ययनं जीवने प्रयोजनाय नास्ति चेत् व्यर्थमस्ति सायणाचार्येण उक्तमस्ति वेदं पठामः अर्थज्ञानं विना वेदं पठति चेत् सः स्थाणुतुल्यः अस्ति इति स्थाणु इत्युक्ते स्तम्भः पिल्लर् एक पिल्लर् इव भवति किं प्रयोजनम् इति मम वाक्यं न सायणाचार्यस्य वेदस्य भाष्यं यः लिखितवान् तस्य वाक्यमस्ति एतत् तस्मात् अर्थम् इत्युक्ते किं मीनिङ्ग् न अर्थम् इत्युक्ते तदपि न चिन्तयतु पठित्वा सम्यक् ग्रहणं कृत्वा जीवने तस्य अनुष्ठानस्य एकः अंशः वा आनेतव्यः नो चेत् अस्मिन् जन्मनि अहं संस्कृतं पठितवान् संस्कृतपठनेन मम बहु अहङ्कारस्य वर्धनम् अभवत् अहम् एतावत् तत् कृतवान् एतत् कृतवान् इति वदति कोऽपि लाभः नास्ति संस्कृतपठनेन विद्या ददाति विनयः इति सुभाषितम् अहङ्कारेण न पाठनीयं तावत् वा ज्ञातव्यं खलु तावदेव इदानीम् अत्र पश्यतु वा इति जलस्य बीजं भवन्तः अपि चिन्तयन्तु अस्माकं जन्म यत्र अभवत् तत्र जलमेव अस्ति जले एव अस्माकं सृष्टिः अभवत् उदरे तत्रैव वकारस्य स्थानं वा इति यदा सम्यक् वा इति उच्चारणं करोति वैखरी उच्चारणं करोतु मध्यमायाम् उच्चारणं करोतु पश्यन्त्यां चिन्तयतु परा अन्यत् किमपि कर्तुं न शक्नुमः परायां तस्य एनर्जी यदस्ति तद् उदरे एव भवति अस्माकम् उदरम् इति स्थाने भवति तत् अनन्तरमस्ति किल अनन्तरं किं र अग्निः कुत्र अस्ति अस्माकं मूलाधारं स्वाधिष्ठानम् इति अस्माकं यदा नाभेः अधः अस्माकं मूलाधारस्य उपरि मध्यभागे द्वयोः मध्यभागे यत्र कामकला भवति तत्र तस्मिन् स्थाने वदति अग्नि वयमपि जानीमः किल अत्यन्त तीक्ष्ण अग्निः कुत्र भवति बुभुक्षा भवति चेदपि वयं नियन्त्रणं कर्तुं शक्नुमः किन्तु कामाग्निः यदा ज्वलति रावणस्य गतिः भवति तस्य नियन्त्रणं कर्तुं न पठति चेत् अन्यस्य पत्नी मम पत्नी इति चिन्तनं भवति तस्मादेव भारते आरम्भकालतः बाल्यकालतः पाठयति सर्वाः महिलाः मातरः इति पश्यतु इति कदाचित् केचन पृच्छन्ति एवं चेत् भारते दुराचारः नास्ति वा कदा आरभ्य दुराचारस्य आगमनमस्ति भारते इदानीं चलति इदानीं कीदृश विद्याभ्यासं ददाति किल महिलानाम्
अथवा पुरुषाणाम् अन्तरङ्गे किं चालयति? महिला पुरुषः इत्युक्ते आपोसिट् पदम् इति पाठयति प्रथमम्। अध्यापकः शिष्यः, महिला पुरुषः। महिला पुरुषः विपरीतपदं न। महिलायाः पूरकशक्तिः अस्ति पुरुषः, पुरुषस्य पूरकशक्तिः अस्ति महिला। महिला पुरुषः स्त्री पुरुष संयोगः यत्र भवति तत्र एव पूर्णता। न केवलं कामकारणेन, तद् कामकारणेन अपि भवति, अनन्तरं ततः एकैकपदम् अग्रे गत्वा गत्वा स्नेहस्य एक प्रेम्णः एव विविधभावान् अस्मान् पाठितवन्तः किल। काम, अनन्तरम् अनुरागः, अनुरागतः अपि अग्रे गच्छति चेत् स्नेहः, स्निह्यति इति भावः, ततोपि अग्रे गच्छति प्रेम, ततोपि अग्रे गच्छति भक्तिः इति भावः किल। अन्तिमभावः अस्ति प्रेम्णः भक्ति। राधायाः भगवतः कृष्णस्य उपरि विद्यमानप्रेम, गोपिकानां भगवतः उपरि विद्यमान भक्तिः, प्रेम पश्यतु। रासलीला कथं वर्णनं करोति, एकवारं भागवतं स्वीकृत्य पठन्तु, तदानीम् अवगन्तुं शक्नुमः। तावत् उत्तमरीत्या तस्य सङ्गीतमपि, तत्रत्य नृत्यमपि, तत्रत्य रागः अपि, सर्वमपि मनसः वर्धनं करोति, इत्युक्ते उपरि उपरि नयति मनः। अतः पुनः अपि कामं प्रति न नयति किल। केवलम् अस्माकम् इतः उपरि जीवनं कर्तव्यं मनुष्येण। इतः अधः चेत् केवलम् उदरविषये, अनन्तरं प्रजननविषये, इत्युक्ते शिशूनाम् उत्पादनविषये, कामविषये एव चिन्तयति चेत् मृगाः अपि कुर्वन्ति एतत्, केवलं मनुष्यः इति न। मनुष्यस्य वैशिष्ट्यम् अनाहतचक्रतः उपरि तस्य जीवनं भवेत्। अनाहतचक्रम् इत्युक्ते किं? हृदयम् इति वदति। हृदयपद्मं तदेव अनाहतचक्रम्। तत्र एव किमस्ति? का तः ठ पर्यन्तम् अक्षराणि, क ख ग घ ङ, ट ठ ड ठ न इति अस्ति किल। तत्र क ख घ ख ङ च छ झ छ ञ ट ठ एवं 12 दलानि सन्ति तत्र अनाहतपद्मे। तत्र ततः यदा जीवनस्य आरम्भं करोति तत्र एव अस्ति अस्माकं वायुः, यकारं। यं वायु आत्मना धूपं कल्पयामि इति तन्त्रशास्त्रे वदति। रम् अग्न्यात्मना दीपं कल्पयामि। अत्र चित्रे पश्यतु, तद् अवगमनार्थमेव चित्राणि दत्तवान्। तत्र किमर्थम् इत्युक्ते तदा वयं पूजां दृष्टवन्तः चेत् वयं स्मरामः। गन्धमत्र नास्ति, गन्धं चन्दनमस्ति पूजायां, तदहम् अग्रे प्रकटयामि, कारणं सूत्रे अन्यत्र अस्ति तद्। जल, गन्ध, पुष्प, धूप, दीप। सृष्टिनिमित्तं जलमस्ति, तस्मात् जलं प्रथमम् उक्तम्। तदनन्तरं सः किं कृतवान्? आकाशतः एव सृष्टिः भवति किल। वेदवाक्यं वयं दृष्टवन्तः। आकाशात् वायुः, वायो अग्निः, अग्नितः आपः, आपतः पृथ्वी। तस्मात् जले एव अस्माकं प्रथमजीवस्य आविर्भावः भवति इति कारणेन वाक् ततोपि पूर्वमस्ति। वाक् कुत्र कार्यं करोति? आकाशे। अवगतं किल। वाक् आकाशे भवति, ततः वायु अग्नि सह मिलित्वा वैखरीरूपेण बहिरागत्वा द्रव्यप्रवेशं करोति। तत्र एव जलेन अनन्तरं भूमिमध्ये तद् वर्धनं करोति। एतस्य सर्वस्य अपि आधाररूपेण भूमिः भवति। अग्रिमसूत्रे तद् भवति। इदानीं पश्यतु। अनन्तरं य इति वायुः अस्माकम् अस्मिन् स्थाने अनाहतपद्मे तस्य वर्णः तत्र उक्तमस्ति हरितवर्णः। जीवः तत्रैव स्फुरति हरितवर्णे। उदरे विद्यमानचक्रस्य पीतवर्णः, ततोपि अधः विद्यमानचक्रस्य
मूलाधारचक्रस्य काषायवर्णः अग्निवर्णः अग्निः एव ज्वालयति किल तत्र ततोपि अधः विद्यमानचक्रस्य मूलाधारचक्रस्य रक्तवर्णः तत्र रक्त काषाय पीत अनन्तरं हरितपर्यन्तम् आगतं वायुः यदा ततः अग्रे गच्छति तदा अत्र अस्माकम् आकाशे आगच्छति आकाशे कदा भवति तदानीम् एव तत्र सर्वविधवर्णाः भवन्ति अनन्तरं श्वेतवर्णः इति केचन वदन्ति नीलवर्णः इति वदन्ति वर्णः वस्तुतः वक्तुं न शक्नुमः आकाशस्य कः वर्णः समुद्रस्य कः वर्णः अस्माकम् अनुभवे नीलवर्णः खलु वयं यदा पश्यामः नीलवर्णः अस्ति तस्मादेव तस्य नीलवर्णः इति वदति अत्र अकारतः अम् इति पर्यन्तम् इत्युक्ते अ आ इ ई सर्वविधस्वराः तत्र कण्ठे भवति तस्य मूलाक्षरं किं वम् अवात्मना जलं कल्पयामि रम् अग्न्यात्मना दीपं कल्पयामि यं वायुआत्मना धूपं कल्पयामि हम आकाशात्मना पुष्पं कल्पयामि आकाशस्य सिम्बल् इव पुष्पाणि एव वयं पूजायां समर्पयामः भवतु तदेव हयवरट् इति सूत्रे अस्ति अत्र हयवरट् इत्यस्य अर्थमपि वयं किञ्चित् दृष्टवन्तः अधिकं भवन्तः स्वयम् अन्वेषणं कुर्वन्तु तत आत्मनः साकाशाकाशात् आकाशात् वायु आकाशादिभूतसम्भवमाः आकाशतः एकैकभूतस्य सृष्टिः भवति इति उक्तवन्तः भूतपञ्चकमिति स एवेति परमेश्वर एवेत्यर्थः पश्यतु सर्वाणि अक्षराणि अकारतः एव आगच्छति अकारं विकारं मिलित्वा एकारम् अभवत् किल आकारम् एकारम् आकारं ईकारं मिलित्वा किम् अभवत् ऐकारम् अभवत् आ ह्रस्वम् आ दीर्घम् एवम् एकमेकमेकम् इ इति मिलति चेत् ऐ इति आगच्छति ततः ऋक् ऋ लृ इति सर्वम् उक्त्वा इदानीं हयवरट् इति आरम्भं कृतवान् व्यञ्जनाक्षराणां पूजायाम् अथवा तन्त्रशास्त्रे अक्षरशास्त्रे मन्त्रशास्त्रे का ख ग ख ङ इत्येव आरम्भं करोति अत्र वेदान्तशास्त्रमस्ति इति कारणेन तत्र ततोपि अग्रे अस्ति इति कारणेन हयवरट् इति आरम्भं कृतवान् कारणं पञ्चभूतात्मकं तदेव उक्तवान् किल मया उक्तं खलु हा आकाशस्य य वायु वा जलं र अग्नि किमर्थं वा प्रथमं लिखित्वा र अनन्तरं लिखितं चिन्तनीयं वा मध्ये एव सृष्टिः भवति तस्मात् यदा वयं सृष्टिः करणीया तस्मिन् समये वम् अवात्मना जलं कल्पयामि यम् अग्न्यात्मना दीपं कल्पयामि यं वायुआत्मना आकाशं कल्पयामि यं वायुआत्मना धूपं कल्पयामि हम आकाशात्मने पुष्पं कल्पयामि एवमेव अग्रे गच्छति पश्यतु हकारादित्यादि तस्मात् वा एतस्मात् आत्मनः आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः इति अग्रे पृथिवी इति तत्र पृथिवी अपि वदति अग्रे सूत्रे वयम् अत्र पश्यामः पृथिवी इत्यपि श्रुतिः एवं यदा उपमन्युमहर्षि अस्ति तदापि महर्षि वेदस्य प्रामाण्यं करोति वेदप्रमाणमस्ति तत्र एतद् अद्य मया उक्तं वा यस्तन सैन्स् दृष्ट्वा अन्य केनापि लिखितं न पश्यतु तस्मात् वा तेन कारणेन एतस्मात् आत्मनः एव सर्वसृष्टिः भवति पर इति शब्दस्य रूपतः एव सर्वसृष्टिः भवति किं भवति आकाशः अनन्तरम् आकाशात् वायु वायोरग्नि अग्नेरापः ततः पृथिवी इति सृष्टिक्रमः पश्यतु अत्र अस्ति लण् इति अन्यसूत्रमस्ति अग्रिमसूत्रम् आधारभूतं भूतानाम् अन्यादीनां च कारणं
अन्नाद्रेतस्ततो बीजः स्ततो जीवः कारणात् कारणत्वाल्लणीश्वरं लणीरितं लण् इति सूत्रं किमर्थं पृथक् लिखितवान् अयुं ऋलक् एवम् अयं हयवरट् लण् इति किमर्थं पृथक् लिखितवान् तत्रैव स्थापनीयमासीत् किल लकारमपि पञ्चभूतानि चेत् कारणं पश्यतु नन्दिकेश्वरेण कथमुक्तम् आधारभूतं भूतानाम् अन्नादीनां च कारणम् अन्नाद्रेत ततो जीवः कारणात् लणीरितं लण् एवमेव अत्र लिखितम् अधिकविवरणं न करणीयं किल अत्र विद्यमानानि चित्राणि अपि भवन्तः अग्रे पश्यन्तु कदापि अत्र मनुष्यस्य अन्तरङ्गे कथं भवति लं रं वं यं हम् इति कथम् अग्रे गच्छति लम् इति यदा पृथिवी अस्ति तत्र कति दलानि भवन्ति अनन्तरं दलतः अन्ते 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 चतुरं वृत्तं भवति चतुरं भवति त्रिकोणः भवति अन्ते बिन्दुः भवति तावत्पर्यन्तं सृष्टिक्रमः कथं भवति इति अत्र एकचित्रस्य उल्लेखनमस्ति अत्र पश्यतु साक्षात् तत्र भूमिमध्ये प्रथमं यदा वयं बीजं कुत्र स्थापयामः भूमौ स्थापयामः ततः एव किं भवति पर्जन्यात् अन्नसम्भवः किल भूमिमध्ये यदा बीजं भवति तत्र जलमपि पतति ततः किं भवति अन्नम् अन्नस्य उद्भवः भवति अन्नं यः मनुष्यः खादति तदेव तस्य रेतः भवति रेतः इत्युक्ते किम् तस्य सप्तधातवः सन्ति किल तत्र शुक्लम् इति यद् भवति रक्तं भवति अस्थि भवति सर्वं वयं जानीमः तत्सर्वं पठामः चेत् आयुर्वेदशास्त्रं पूर्णतया पठनीयं ततः अन्ततो गत्वा रेतः इति भवति अस्माकं शरीरं यदा कर्तनं कृत्वा कुत्रापि पश्यति चेत् तत्र जीवः अथवा रेतः कुत्र अस्ति इति द्रष्टुं शक्नोति वा न विकाराणाम् अग्नि वायुकारणेन बहूनि विकाराणि विज्ञानानि च सम्मिल्य सम्भूय एव मनुष्यस्य अन्तरङ्गे रेतः इति भवति सः रेतः एव जलरूपेण आगच्छति तदेव तस्य अर्धभागं या भवति तस्मिन् तद् योजयति तत्र तद् भूमिमध्ये कथं वर्धनं प्राप्नोति बीजं तादृशं गर्भपात्रे शिशु वर्धनं प्राप्नोति इति सृष्टिक्रमः तत्र हयवरट् लण् इति सूत्रेण उक्तमस्ति लण् इति किमर्थं पृथक् उक्तं सर्ववस्तूनामपि आधारः भूमिः अस्ति भूमिमध्ये एव सर्वं वर्धनं प्राप्नोति कारणं भवति सर्वस्यापि कारणं किल भूमिमध्ये बीजं स्थापयति चेत् ततः वर्धनं भवति तदेव बीजस्य मम शिशु भूमितः न भवति इति अहं वदामि किन्तु भूमितः विद्यमान अन्नं खादित्वा एव मयि सा शक्तिः आगच्छति नो चेत् वायुतः तत् स्वीकर्तुं मम आकाशतः स्वीकर्तुं मम ज्ञानं नास्ति पूर्वं ऋषीणाम् आसीत् इति वदति किल दृष्टिद्वारा पुत्रः अभवत् इति वदन्ति कः अर्थः दृष्टिद्वारा अग्निं प्रेषयितुं सः शक्नोति कुमारस्य जननविषये स्कन्दपुराणं स्वीकृत्य पठन्तु तदानीं सम्यक् तत्र विवरणं करोति एतादृशविषयेषु भवतु वयम् अग्रे गच्छामः आधारभूतं भूतानाम् अन्नादीनां च कारणम् अन्नाद्रेतस्ततो जीवः कारणात्त्वाल्लणीश्वर एतस्मात् परमेश्वरात् भूतपञ्चकम् आकाशादिकं प्रपञ्चकारणम् आसीदित्युक्तं तत्र आकाशादिभूतचतुष्टयमेवोक्तं न पृथिवीत्याकाङ्क्षायाम् आधारेति भूतानां प्राणिजातानाम् उद्भिज स्वेदज जरायुज अण्डजातीनां प्रधान आधारत्वात्
कारणत्वाद् आधारभूता पृथिवी पुनश्च अन्नपानादीनां कारणत्वाद् प्रत्येकत्वेन लणित्युदीरितम् इत्यर्थः अन्नाद्रेत इति न्यायात् पश्यतु अन्नाद्रेत इति श्रुतिवाक्यमस्ति रेतः कुतः भवति अन्नात् इति तत्र उक्तमस्ति वयमपि चिन्तयामः चेत् अवगन्तुं शक्नुमः तस्मादेव वदति किल यदा शिशोः जन्म दातव्य उत्तमानि वस्तूनि खादनीयानि तस्मिन् सन्दर्भे यदा मातुः गर्भपात्रे शिशु उद्भवः भवति तदापि उत्तम औषधपूर्णकार्याणि तया आहारः करणीयः इत्युक्ते कः अर्थः केवलं भोजनं न श्रवणं स्पर्शनं सर्वविध पञ्चेन्द्रियद्वारा ताद् उत्तमानि कार्याणि श्रोतव्यानि तदनुसारम् अनुसृतं भवति शिशु तदर्थमेव षोडशसंस्कारः गर्भाधानं पुंसवनं सीमन्तोन्नयनं जातकर्मं नामकरणम् इत्यादि आसन् तस्मिन् विषये यदा कदापि वयम् अग्रे पठामः अन्यदपि एककार्यमत्र उक्तमस्ति उद्भिजं स्वेदजं जरायुजम् अण्डजं चतुर्विधसृष्टिः उद्भिजम् इत्युक्ते किं भूमितः सस्यानि सन्ति किल बीजतः एवम् उपरि आगच्छति उद्भिजं स्वेदजम् इत्युक्ते अस्माकं वा यस्य कस्यापि स्वेट् अस्ति मलिनवस्तुतः जन्म प्राप्नोति अथवा जरायुजम् अथवा इत्युक्ते यदा प्रसूतिः भवति तादृश मनुष्यस्य इव अनन्तरम् अण्डजं यदा कुक्कुटस्य अण्डात् तस्य जन्म पक्षिणः बहूनां पक्षिणः एवं भवति अण्डतः जन्म एवं चतुर्विधमेव सृष्टिः भवति इति तेन अस्मिन् सूत्रे उक्तम् शब्दस्पर्शरूपरसगन्धाश्च नाम व्योमादीनां गुणा ह्येते जानीयात् सर्ववस्तुषु पश्यतु काख काखङ्ग चाच चाचञ्ज टाठ टाठण्ण तात दाथन्न पाप वापम्म इति अस्ति किल तत्र आकाशः शब्दः वायुः स्पर्शः अग्निः रूपम् आपः रसः पृथ्वी गन्धः एतदहम् उक्तवान् किल यदा अधः आगच्छति वयं स्वयमेव अवगन्तुं शक्नुमः यदा पृथ्वीतः गन्धः इति उक्तवन्तः अस्माकं पूर्ण अवगमनं न आसीत् किन्तु वयम् अवगन्तुं शक्नुमः पृथ्वीतः एव गन्धस्य उत्पत्तिः अस्ति कथं तद् ज्ञातुं शक्यते तर्कसङ्ग्रहं स्वीकृत्य भवन्तः पठन्तु तर्के तस्य तर्कसङ्ग्रहः इति न्यायशास्त्रस्य आरम्भग्रन्थः तत्र वदति पृथ्वीतः गन्धः भवति इति अहं कथम् अवगच्छामि आपः जलतः किं भवति रसः टेस्ट् इति जलतः वयम् अवगच्छामः अग्नितः रूपं किल अग्नि यदा इन्द्रियाणां प्रति आगच्छति नेत्रमेव अग्नि किल नेत्रमेव तस्य प्रतिनिधानं करोति नेत्रतः वयं किं पश्यामः रूपं किल वायु इत्यस्य त्वक् एव भवति अग्रे वदति तद् तत्र किम् अवगच्छामः स्पर्शः आकाशः एव कर्णः शब्दः शब्दं कर्णद्वारा वायुः स्पर्श त्वक् द्वारा अग्निः नेत्रद्वारा आपः जिह्वा द्वारा पृथ्वी घ्राणेन्द्रियद्वारा मनुष्यः आहरति एतदेव आहारः एतानि वस्तूनि वयं मैटर् इति यदा रूपं प्राप्नोति ततोपि पूर्वं सूक्ष्म अवस्थायामेव शब्दस्पर्शरूपरसगन्धाः इति वयं स्वीकुर्मः इत्यर्थः ततः पृथिव्यादीनां कारणत्वेन स्थितानां तन्मात्राणाम् उत्पत्तिक्रममाह आह इत्युक्ते वदति शब्देति व्योमादीनाम् इति व्योमादीनां गुणानि एककारणानुत्पत्ति क्रमेतान् जानीयात् सर्ववस्तुष्यति अत्र केषाञ्चित् ग्रन्थे आकाशादिक्षकारान्ताः 36 तत्त्वमयाः कतिचिन्
तन्त्रराजादिग्रन्थे पञ्चभूतक्रमेण लिपिप्रकारेण एवम् अन्यत्र बीजनिर्णयभेदाः बहवः सन्ति। अतः तु तन्त्रोक्तप्रकारेण उद्घाटितं पञ्चवर्गेषु अन्तिमवर्णाः शब्दस्पर्शरूप शब्दस्पर्शादयो गुणाः इति वचनात् सर्वजगत्कारणभूतस्य वर्णरूपपुरुषस्य सर्वेषां च इति व्योमादिगुणाः इत्यर्थः। इदानीम् एकैकस्य गुणः कथं भवति भिन्नभिन्नरीत्या विवरणं कृतमस्ति। कुत्रचित् 36 तत्त्वम् एव वदन्ति, 36 तत्त्वानि। तत्र एतस्य भिन्नरीत्या व्याख्यानं कृतमस्ति। किन्तु अत्र उक्तं किल, कुत्र अस्ति पञ्चभूतक्रमेण लिपिप्रकारेण कुत्र अस्ति, कतिचिन् तन्त्रराजादिग्रन्थे तन्त्रशास्त्रस्य केषुचित् ग्रन्थेषु एवं वदति लिपिप्रकारेण, इत्युक्ते यदा वयं पठामः तदा तादृशम् अ आ इ ई तादृशरीत्या क ख ग ख ङ इति तादृशरीत्या 49 लिपयः इति पूर्वम् एकत्र महोदयेन उक्तम्, उपमन्यु ऋषिणा उक्तं। तत्र एवम् अन्यत्र बीजनिर्णयं कथं करोति, बहुविधभेदाः सन्ति। तत्र भिन्नभिन्नरीत्या ऋषिणः तत्र गवेषणं कृतवन्तः। अत्र तु तन्त्रोक्तप्रकारेण अत्र उद्घाटितम्। अस्माकं पुरतः ञमङ्गणनम् इति किमर्थम् उक्तवन्तः, तन्त्रशास्त्रम् अनुसृत्य अत्र मया उच्यते इति ऋषिणा अत्र उल्लेखनं कृतं। तस्य पश्यतु, पञ्चवर्गेषु अन्तिमवर्णाः शब्दस्पर्शादयो गुणाः, ते शब्दस्पर्शादि गुणाः सन्ति। इदानीं भवन्तः सम्यक् अवगन्तुं शक्नुवन्ति। तत्र कानि अक्षराणि सन्ति, ञ म ङ न न नम् इति किल, ञामाङ्गाणा। एकैक अक्षरं भवन्तः उच्चारणं कृत्वा पश्यतु। उच्चारणसमये वयम् अवगन्तुं शक्नुमः, ज्ञ इति वदति चेत् कुत्र चलति। बहु किमपि उपकरणमस्ति चेत् उपकरणेन अवगन्तव्यं, सम्यक् उच्चारणं करणीयं। ज्ञ इति कथम् उच्चारणं करोति, म इति कथम् उच्चारणं करोति, ङ इति कथम् उच्चारणं करोति, न इति कथम् उच्चारणं करोति, न इति कथम् उच्चारणं करोति किल। तातदाथ न इति दन्त्यमस्ति किल, न इति वदति चेत् अहं दन्तस्य पृष्ठतः मन्दं स्पर्शं करोति, न मूर्धन्यमस्ति किल, ङ इति कण्ठ्यमस्ति किल, अकुहविसर्जनीयानां कण्ठः। अनन्तरं म इति ओष्ठ्यमस्ति। अनन्तरं ज्ञ इति अस्ति किल, ज्ञ इत्युक्ते कुत्र अस्ति, अत्र अस्माकं तालु अस्ति किल, तालु मध्ये अस्ति। तस्मात् तालु मध्ये स्पर्शं करोति चेत् किं चलति, कर्णस्य अत्यन्तसूक्ष्मचलनं भवति। तत्र ज्ञ इति कृत्वा पश्यतु, भवतामपि ज्ञ इति सम्यक् ज्ञ इति उच्चारणं करोति चेत् ज्ञानं ज्ञानम् इति नास्ति, तत्र कवर्णस्य उच्चारणम् आगच्छति। ककारस्य ज्ञा इति वदति चेत् ज्ञानी सैल् सिंह इति वयम् उक्तवन्तः किल, ज्ञानी सैल् सिंह इति अस्ति। ज्ञ इति वदतु। तालु इत्युक्ते एकलघु जिह्वा अस्ति किल अन्तः, तत्र यदा स्पर्शः भवति ज्ञ इति आगच्छति, कर्णद्वयं मन्दं चलति, सूक्ष्मचलनं। ञकारसहितमन्त्रमस्ति चेत् आकाशे बहु कार्यं करोति। तत् अस्माकं कर्णयोः मध्ये आकाशः अस्ति खलु, तत्र तद् बहु कार्यं करोति। चिकित्सामपि कर्तुं शक्नुमः। कोऽपि वैद्याः मां शृण्वन्ति चेत् कृपया एतादृशविषयेषु गवेषणं कुर्वन्तु, समग्रविश्वस्य कृते उपयोगाय भवति किल। यदा अत्र उक्तवन्तः पञ्चभूतानाम् अक्षराणि, अनन्तरं
इदानीं तेषां गुणानाम् अक्षराणि इदानीं हा इति करोति चेत् सम्यक् अवगच्छामः हा इति करोतु आकाशतः अत्र कर्णतः वायु गच्छति बहिः अस्ति वा नास्ति वा भवन्तः उक्त्वा पश्यन्तु हा इति उक्त्वा पश्यतु हकारम् आगच्छति किल वायुः अत्र न द्रष्टव्यम् एवं वायुः आगच्छति सूक्ष्ममस्ति एतत् सर्वं हा इति वदति अहं जानामि वायु मध्ये आगत्य स्थानद्वयं प्रति त्यजति तत् भूतविषये अस्ति अत्र गुणविषये ततोपि किञ्चित् स्पष्टं ज्ञ इति वदतु वयं सम्यक् तत्रैव तस्य स्थानं ततः तस्य अग्नि तत्रत्य वायुः एवम् आकाशे सञ्चरति ततोपि स्पष्टमस्ति किल न इति पश्यतु कुत्र अस्ति दन्तस्य पृष्ठतः किल न इति तस्य स्थानं तदस्ति न इति अहं वदामि तत्र एक चलनं भवति तत्र स्पर्शः एकं तद् विना तस्य सूक्ष्मचलनमपि भवति न इति अनन्तरं न ततोपि मध्ये अस्ति एतदग्रे वदति एतेन एव इतः एव सत्त्वरजस्तमो गुणाः भवन्ति मयि सत्त्वगुणः अस्ति वा रजोगुणमस्ति वा तमोगुणमस्ति वा इति ज्ञात्वा एतादृश अक्षराणाम् उपासनया देव्याः मायादेव्याः अथवा परमेश्वरस्य कटाक्षेण अहम् उपरि इत्युक्ते सत्यं यत् ज्ञानमस्ति तत् प्राप्तुं शक्नोमि इत्यर्थः अत्र पश्यतु झभञ् अग्रिमसूत्रं वाक्यानि च झ भ ज्ञासीत् विराट् रूपात् चिदात्मनः सर्वजन्तुषु विज्ञेयं स्थावरादौ न विद्यते वर्णानां तु ये वर्णाः ये कर्मेन्द्रिय मयाहिते पश्यतु एतत् किमस्ति ख ठ ध क्ष अग्रिमं झभञ् घटधष् सर्वभूतानां पादपाणिपायु उपस्थ वाक्पाणिपादपायु उपस्थं तत्र वाक्पाणि कुत्र अस्ति वाक्पाणि च झाभा अनन्तरं घटदश सर्वभूतानां पादपायु उपस्थम् अत्र एकैक अक्षरं भवन्तः सम्यक् तत्र गवेषणं कृत्वा कदाचित् अहम् इदानीं वदामि अहं परीक्षणं न कृत्वा न दृष्टवान् किन्तु तत् अत्र तस्य साहित्यं दृष्ट्वा वदन् अस्मि भवन्तः तत् अनुभवतले आनेतुं प्रयत्नं कुर्वन्तु वाक् इति अस्ति किल छ इति वदति चेत् अस्माकं वाक् इति कर्मेन्द्रियमस्ति किल तत्र एक विद्युत् प्रवाहः भवति वायुः अपि भवति भ इति वदति अस्माकं पाणि कृते तद् भवति कथम् इति चिन्तनीयं तस्मादेव योगायाम् एतत् यदा उपरि नयति अधः नयति तस्मिन् समये भ अथवा अन्यत्र झा इति अक्षराणि करणीयानि इति वदन्ति योगशास्त्रे मन्त्रशास्त्रे किं वदति तस्य उच्चारणं सन्दर्भे करणीयम् इदानीम् अत्र न्यासं करणीयं भा अस्त्राय भट् इति वदामः वयं भवन्तः जानन्ति किल यदा वयम् अङ्गन्यासकरन्यासादि कुर्मः पूजासन्दर्भे तदानीम् अस्माकं प्रकृतितः रक्षणार्थं हस्तम् उपयुज्य वयम् अस्त्रं कुर्मः तत्र पाप्फ एतद् भा न द्वितीय भा पाफट् इति अस्ति तत्र किमर्थं भट् इति आगच्छति तत्र पाणि तत्रापि कार्यं करोति अस्मिन् भा मध्ये अपि अन्तरङ्गिकं कार्यं करोति पश्यतु अनन्तरं किं घ ढ ध ष घटदश किमस्ति पाणि अनन्तरं पादस्य किमस्ति ख ख इति उच्चारणं कुर्मः चेत् पादं प्रति अस्माकं विद्युत् सञ्चारः भवति
ठ इत्युक्ते पायु, अनन्तरं ध इत्युक्ते उपस्थं, जानाति किल? पायु उपस्थम् इत्युक्ते विसर्जनेन्द्रियं जननेन्द्रियं च. ठकारस्य उच्चारणेन जननेन्द्रिये, ठकारस्य उच्चारणेन अस्माकं विसर्जनेन्द्रिये च. तदा ठ इति वदति चेत् कदाचित् जनन विसर्जन इन्द्रियमपि एकमेव भवति किल? विसर्जनेन्द्रियं भिन्नमपि भवति, शरीरे सर्वत्रापि भवति, रोमकूपद्वारा अपि विसर्जनं करोति. तत्र सर्वत्र एतस्य अक्षरस्य उच्चारणेन तस्य शक्तिप्रसारः भवति इत्यर्थः. पश्यतु, ततः सूत्राभ्यां कर्मेन्द्रियवर्गम् उद्घाटयति. वाक्पाणी चेति विराट् रूपस्य शिवस्य पाणिजातस्य च जकार भगारौ स्थावरादिषु विना विराट् रूपं विज्ञेयमित्यर्थः. अथ क्रमप्राप्तं किं पादादिगमाः क्रमशः ततः एव घटधष् इति परमार्थतः परमशिव सकाशात् परमशिव सकाशात् इमे कर्मेन्द्रियगणाः सर्वजन्तूनां पादपायु उपस्थाः ख ढ ध वर्णाः जाता इत्यर्थः. तत्र किमर्थं झ भ इति पृथक् उक्तम्? बहूनां प्रकृति मध्ये वयं पश्यामः चेत् कर्मेन्द्रियाणि सर्वाणि सर्वेषां न भवति. तत्र मनुष्यसृष्टिः पूर्णा अस्ति, तत्र सर्वमपि अस्ति. तस्मिन् विषये इदानीं विवरणं न करोमि, अग्रे गच्छामः. जपघटदश् इति अस्ति अग्रिमं. पश्यतु, श्रोत्र त्वक् नयन घ्राण जिह्वाति इन्द्रियपञ्चकं सर्वेषामपि जन्तूनाम् ईरितं जपघटदश्. पश्यतु, सर्वेषामपि जन्तूनाम् एतत् सर्वम् आन्तरिक इन्द्रियाणि सन्ति. बहिः द्रष्टुं न शक्नुमः चेदपि अत्र वदति जपघटदश् इति. वेद माहेश्वर नन्दिकेशेन उक्तमस्ति, श्रोत्र त्वग्नयन घ्राणजिह्वादिन्द्रियाणि सर्वेषामपि जन्तूनामीरितं जपघटदश्. अत्र पश्यतु, अत्र आत्मा इत्युक्ते एकः प्रकाशः, अहं, ततः मनः, बुद्धिः, अहङ्कारः, ततः पञ्चेन्द्रियाणि. इतः अनन्तरं वयं जानीमः, इतः कर्मेन्द्रियाणि आगच्छति. कर्मेन्द्रियाणां द्वारा वयं कर्म कुर्मः, कर्मतः वयं पुण्यपापं सम्पादयामः. तद् सर्वं वयं जानीमः. उपरि प्रयाणार्थम् एकः मार्गः. नेत्रद्वारा, घ्राणद्वारा, कर्णद्वारा, जिह्वाद्वारा, अनन्तरम् अत्र त्वक् द्वारा, त्वक् निमित्तमेव एतत् प्रदर्शितमस्ति. एतानि ज्ञानेन्द्रियाणि द्वारा वयं विषयाणां ज्ञानं प्राप्नुमः. अथ क्रमप्राप्तं ज्ञानेन्द्रियसम्भवमाः. श्रोत्रेति वर्गाणां मध्यमवर्णे ज्ञानेन्द्रियगणः स्मृतः. कण्ड, वर्गाणां मध्यमवर्णमस्ति. किमर्थं? तत्र तत्र उक्तमस्ति ज ब ग ड द. किं कारणं? मध्यमवर्णे ज्ञानेन्द्रियं किमर्थं वदति? वस्तुतया क छ ठ त प अस्ति किल? ख छ ठ त प ग ज ड त भ घ छ ढ ध भ. अनन्तरं यमगणनम्. अत्रापि एकः क्रमः अस्ति. अनन्तरम् एवमपि एकः क्रमः अस्ति, क ख ग ख ङ. अत्र पश्यतु, ग ज ब ग ड द श. ग मध्ये आगतं, तस्यापि कारणमस्ति. नो चेत् ग इति प्रथमं वक्तव्यं किल? अत्र ज इत्येव आरम्भः. तद् अस्माकं जीवने
यदा क्रमः भवति तदनुसृतमेव ज इति कस्य इति पश्यतु बा इति कस्य ज्ञानेन्द्रियस्य ड इति कस्य ज्ञानेन्द्रियस्य द इति कुतः इति पश्यामः चेत् अवगन्तुं शक्यते इति वचनशासन जपगणदश वर्णसमूहो ज्ञानेन्द्रियगणः इति तस्य सर्वत्र एव ज्ञानेन्द्रियगणः समुत्पन्नः इति सर्वत्र सर्वेषां प्राणिजातानाम् एते वर्णाः ज्ञानेन्द्रियाणां जनका इति वा ज्ञातव्यम् इत्यर्थः जपगणदश इति अभवत् इदानीं पश्यतु ख फ छ ठ त च ट च ट त व खपच्छटथ चटतौ प्राणादिपञ्चकं चैव मनोबुद्धि अहङ्कृतिः बभूव कारणत्वेन घ फ छ ठ थ त व किल वर्गद्वितीयवर्णोत्थाः प्राणाद्या पञ्चवायवः मध्यवर्गत्रयाज्जाता अन्तःकरणवृत्तयः अत्र भविष्यदेव सूचयति 10 निमेषमेव शीघ्रं वदतु इति वयं स्वयं चिन्तयामः इदानीं क्रमशः अत्र किं किम् अस्ति तदहं वदामि तस्य परीक्षणं स्वयम् अवलोकनं सर्वं स्वयं कुर्मः वयम् एतावत्पर्यन्तं कृतवन्तः खलु घ इत्युक्ते प्राणः ध इत्युक्ते अपानः छ इत्युक्ते व्यानः ठ इत्युक्ते उदानः थ इत्युक्ते समानः किम् एतत् पञ्चप्राणाः किल प्राणापानव्यानोदान समानामे शुद्ध्यन्तां ज्योतिरहं विरजा विवात्मा भूयासं स्वाहा इति मन्त्रः अस्ति अत्र पश्यतु कथं ख इति उच्चारणं कृत्वा पश्यतु अन्तरङ्गे विद्यमान प्राणः सम्यक् भवति ख इत्यस्य उपासनां करोति चेत् ख इत्यस्य देवः कः इति द्रष्टव्यं घ इत्यस्य शक्तिः का इति द्रष्टव्यम् अनन्तरं फ इत्युक्ते भवन्तः एव उच्चारणं कृत्वा पश्यतु प फ किल अधः वायुः गच्छति अपानवायुः कार्यं करोति छ इत्युक्ते पश्यतु नाभितः आरभ्य समग्रशरीरे तद् व्याप्तं भवति तस्य नाम एव व्यानः इति वदति अनन्तरं ठ इत्युक्ते उपरि आगच्छति ठ इति उक्त्वा पश्यतु भवान् नाभि केन्द्रीकृत्य विचिन्त्य एकवारं ठ इति उक्त्वा पश्यतु एकवायु उपरि आगच्छति इति अनुभवं वयं प्राप्तुं शक्नुमः ध इति वदतु समानरीत्या भवति कुत्रापि वायुः उपरि अपि न गच्छति अधः अपि न गच्छति अत्र सर्वत्र प्रसारमपि न करोति किमपि न समानतया किल ठ इति वदति किञ्चित् तत् तालस्य एव अस्ति दन्तस्य पृष्ठतः गत्वा ध इति उक्त्वा अन्तरङ्गवायुः तस्य अवलोकनं करोतु एकैकवारम् उच्चारणं कृत्वा पश्यन्तु इतोपि अग्रे अस्ति तद् च ट त इत्युक्ते मनः बुद्धि अहङ्कारं च इत्युक्ते मनः ट इत्युक्ते बुद्धि त इत्युक्ते अहङ्कारः इति अत्र नन्दिकेशेन उक्तम् ततः प्राणादिपञ्चक मनोबुद्ध्यहङ्काराः समुन्मील्यन्ते प्राणादिति वर्गेति एतैरष्टवर्णैः प्राणादिपञ्चकं मनो बुद्धि अहङ्कारश्च जगतां कारणत्वेन सम्भूता इत्यर्थः पश्यतु परमात्मनः कथं सृष्टिः भवति इति कथं क्रमशः आनीय अस्माकम् अनुभवेन सह तस्य व्याख्यानं कुर्वन् इदानीं ख फ छ ठ त चटतौ अष्टाक्षराणां सूत्रं प्रति आगतम् अग्रे अस्ति कपै प्रकृति पुरुषं चैव सर्वेषामेव सम्मतं सम्भूतमिति विज्ञेयं कपैः स्यादिति निश्चितं का इत्युक्ते प्रकृतिः प इत्युक्ते पुरुषः इत्युक्ते परब्रह्म माया तस्मादेव सर्वविधमाया शक्ति कथं वर्णनं करोति काली इति वदति
ककारस्य तत्र ककारस्य एव प्रयोगं कुर्वन्तः काली अस्ति किल उग्ररूपं सर्वं रुधिरकाली इति सर्वं वदति तस्याः ध्यानं मूलमन्त्रः तस्य वर्णनसमये तत् सर्वं वयं द्रष्टुं शक्नुमः अस्माकं रामकृष्णपरमहंस तस्य उपासनायां तावत्पर्यन्तं सा काली तादृशरूपमेव कुत्रापि प्रसिद्धं नासीत् किल तत्र जिह्वा बहिः किल अनन्तरं हस्ते कण्ठे कपालानां माला हस्ते अनन्तरं किं खड्गः सर्वविध आयुधानि सर्वेषां देवानाम् आयुधानि सर्वविधशक्तिः सम्भूय एकत्र भवति शूलं किल सर्वम् एकत्र भवति सा एव प्रकृति इति वदति माया इति वदति सा एव पा इत्युक्ते निश्चलपरब्रह्मः परमपुरुषः तत्सर्वं विचिन्त्य अस्माकं ध्यानेन स्वयमेव अवगन्तव्यं ततः सर्वप्राणिकारणत्वेन अत्यन्तवर्गद्वयात् अक्षरग्रहणेन सम्पुटीभावं प्रकृतिपुरुषात्मकं प्रकाशयति प्रकृतिम् इति ककार पकारजातौ प्रकृतिपुरुषा इत्यर्थः षषसर् पश्यतु सत्त्वं रजस्तम इति गुणानां त्रितयं पुरा समाश्रित्य महादेव षषसर् क्रीडति प्रभो शकारात् उद्भूति शकारात् तामसोद्भव सकारात् सत्त्वसम्भूतिर् इति त्रिगुणसम्भवः अत्र पश्यतु त्रिगुणं शा राजसं शा तामसं सा सत्त्वम् अत्र कथं तद् वर्णितमस्ति पश्यतु रजोगुणस्य होमकुण्डे एकचित्रमेव एतत् होमकुण्डस्य कृष्णवर्ण अनन्तरं रक्तवर्ण श्वेतवर्ण तमसः भवति ततः रजोगुणः ततः सत्त्वगुणं प्रति मनुष्यस्य प्रयाणमेव ततः अग्निः ततः आहुतिः आहुतिद्वारा अग्निवायुद्वारा तद् उपरि गच्छति कथम् उपरि गच्छति तेन सह एते ऋषिणः सर्वे ये ऋषिणः तत्र उपविशन्ति ते सर्वे मिलित्वा मन्त्रमयशरीरमपि ददाति तदा मन्त्रमय एतद् अस्माकम् अन्तरङ्गे विद्यमान एक होमकुण्डमेव अस्माकं होमकुण्डमेव अत्र दर्शितमस्ति अस्माकम् अन्तरङ्गे अपि अस्ति वयं प्रतिदिनं होमं कुर्मः किल ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना इति गीताश्लोकः तत्र एतस्य सम्पूर्णविवरणमस्ति अत्र सामान्यजीवने अवगन्तव्यं चेत् शा षा सा कथं रजोगुणं तमोगुणं सत्त्वगुणं भवति इति एकैक अक्षरं कुतः तस्य उत्पत्तिः इति पश्यतु शा इत्युक्ते किं ष मूर्धन्यषकारम् इति वयं वदामः अत्र मूर्धभागे श इति कुतः आगच्छति तालुस्थानतः आगच्छति स इति कुतः आगच्छति दन्तस्य पृष्ठतः आगच्छति तस्य स्थानं शा षा सा तस्य स्थानं किं प्रथमं सम्यक् उच्चारणं करणीयं श ष स तदानीं तस्मिन् स्थाने एव अस्माकं स्पर्शः भवति तत्र एव वायुः चलति तत्र एव एकैकगुणस्य उत्पत्तिः भवति तदा तदर्थं कीदृशानि भोजनानि करणीयानि इति वदति इतोपि अधः गच्छति चेत् अत्र अस्मिन् सूत्रे तावत् सर्वं न वदति षषसर् इति उक्त्वा तत्र अवस्थात्रयं निरूपयति सत्त्वम् इत्यादि पुरा सृष्टेः प्राक् श ष स वर्णसम्भूतान् सत्त्वरजस्तमो गुणान् आश्रित्य परमशिवः सर्वभूतेषु क्रीडति इत्यर्थः भगवतः क्रीडा तदेव नृत्यम् इति उक्तवन्तः आरम्भे
किल नृत्यतः एव एतत् सर्वम् आगतम् रासलीलातः एव एतत् सर्वम् आगतम् अस्माकं जीवने अपि रासलीलातः एव अन्यसृष्टिः भवति किल ताण्डवं लास्यं भवति चेदेव अन्यत् सर्वं चलनं भवति कर्म तादृशकर्म करणीयं चेत् कथम् अक्षराणां विषये ज्ञानं प्राप्य कथं क्रीडनीयम् अक्षराणि स्वीकृत्य इति भगवान् अत्र पाठयति हल् इति पश्यतु तत्त्वातीतः परः साक्षी सर्वानुग्रहविग्रहः अहमात्मा परो हल्स्याम् इति शम्भुस्थिरो दधे पश्यतु अन्तिमसूत्रे हल् कथं समापितवान् तत्त्वातीतः परः साक्षी सर्वानुग्रहविग्रहः अहमेव आत्मा परो हल् स्यात् इति शम्भु स्थिरो अभवत् पश्यतु भगवतः अन्ते भक्त भक्तस्य अन्ते भगवान् कोऽपि भेदः नास्ति भक्तः भगवान् भक्ता भगवान् एतयोः मध्ये कोऽपि भेदः नास्ति इति उक्त्वा तत्र नन्दिकेश्वरः वदति अहम् एव ब्रह्म तस्य कारणमपि वदति वृथा वा हा इत्युक्ते शिवः इति प्रमाणमस्ति कथं वदति सर्वतत्त्वजनकः स्वयं तत्त्वातीत इति ज्ञापनार्थम् एतत् सूत्रं हकारेत्याह तत्त्वातीत इति सर्वानुग्रहसाक्षी तत्त्वातीतो हल् स्यात् इति हल् स्यामिति ढक्कानिनादव्याजेन सर्वेषां मुनिजनानां तत्त्वम् उपदिशन् तिरोधते इत्यर्थः हकारः शिववर्णः पश्यतु स्यादिति शैवागमस्थितिः शैवागमे एतद् उक्तमस्ति हकारः इत्युक्ते शिवनेव हा इत्युक्ते शिवनेव तस्मात् शिवः एव इति कारणेन तत्र अन्तिमसूत्रं हल् इति उक्त्वा प्रथमसूत्रम् अयून् इति उक्त्वा ह भवति चेत् परमशिवः एव स ह एव अहम् इति उक्त्वा माहेश्वरसूत्राणि अत्यन्त उत्तमरीत्या परब्रह्म मूलप्रकृतिः ततः आरभ्य माया किल ततः कथं कथं सृष्टिक्रमः पञ्चभूतानां प्रति कथं गच्छति पञ्चीकरणप्रक्रिया पञ्चभूततः पञ्चतन्मात्राः ततः पुनः आगत्य किं भवति तेषां गुणाः भूतानां गुणाः गुणतः अपि ज्ञानेन्द्रियाणि ततः कर्मेन्द्रियाणि अत्र आगत्य कर्मरूपेण परिवर्तनं भवति अस्माकं प्रवृत्तिः अस्माकं कर्म मम वाक् रूपेण मम पञ्च इन्द्रियाणां द्वारा मम प्रवृत्तिरूपेण अहम् एतत् सर्वं मयि स्वांशीकर्तुमपि शक्नोमि मम अन्तरङ्गतः एतत् एकमेकं कथम् अहं शुद्धं करोमि तदर्थम् आन्तरिकयात्रा कथं करणीयम् इति 10,000 वर्षेभ्यः पूर्वं किल उपमन्युकालः एव कथा महाभारते अस्ति उपमन्यु इति कथापात्रम् उपनिषत् मध्ये अस्ति ततः पूर्वम् उपनिषत् काले यस्मिन् काले भारते सरस्वती नदी प्रवहन्ती आसीत् तस्मिन् काले सरस्वत्याः तटे उपनिषदां रचना यदा अभवत् समग्रविश्वे सर्वविध जनाः यस्मिन् कस्मिन्नपि किं वदामि मूढजन्मनि यदा आसन् तस्मिन् सन्दर्भे अस्माकं हिन्दुसंस्कृतिः कीदृशानि कार्याणि प्राप्तम् एकवारं तत्र चिन्तनं प्रेषयतु अक्षरविज्ञाने एतावत् कार्यमस्ति इति तस्य एकम् अंशमपि अहं विवरणं कर्तुं न शक्तवान् कारणं मयि तादृशी शक्तिः नास्ति तस्मात् एकम् अंशमपि अहं विवरणं कर्तुं न शक्तवान् किन्तु
अस्माभिः अवगन्तव्यं तादृशसन्दर्भे वयं कियत् अग्रे गन्तव्यम् अस्माकं मस्तके भारतीयानाम् अस्माकं मस्तके विशिष्य संस्कृतम् इच्छन्ति संस्कृतिम् इच्छन्ति इति एतादृश पुण्यपवित्रजीवनं कर्तुं भगवान् अस्माकं कृते अवसरं दत्तवान् अस्मान् भगवान् चितवान् तत्र अस्माकं दायित्वमपि अस्ति एतादृशशास्त्राणां समग्रसमाजे एतस्य व्याप्तिः भवेत् विष्णु भगवतः कार्यम् अस्माभिः करणीयं भगवान् विष्णुः कथं सर्वत्र व्याप्नोति तादृशरीत्या एतस्य शास्त्रस्य सर्वविधप्रचारकार्ये अस्माकं सर्वेषां मनसि परमात्मा चैतन्यं परमशिवः डमरुद्वारा नन्दीश्वरद्वारा महर्षिपरम्पराद्वारा शिक्षकाणां द्वारा मातापितृद्वारा अस्माकं परम्परापर्यन्तम् अस्माकं हृदयपर्यन्तं प्रापयितुम् अस्मिन् लोके ये ये प्रयत्नं कृतवन्तः तेषां सर्वेषां पादकमले शतकोटिप्रणामान् वयं समर्प्य अद्यतनवर्गं नटराजस्य पुरतः तस्य क्रीडा एव एषा इति विचिन्त्य वयं समर्पयामः। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। ॐ नमः शिवाय। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।